बृहस्पति पंचेतां सोस्मरे नित्यं वेदवाणी प्रवर्तते अजस्याः प्रीतिवर्णस्याः यजुर्वेदो चतुर्थवे वामे कुले सपास्तु भूतिदो मंगलप्रदाः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर् साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तेन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। मंगलम भगवान् विष्णु मंगलम गरुड़ध्वजः मंगलम पुंडरीकाक्ष मंगलाय सुतनो हरिः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। अपवित्रः पवित्रो वा पुरुषः सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सवैयाभ्यन्तरः शुचिः। विष्णु पुण्डरीकाक्षां पुनातं मां श्रीराजमन्यम्। ॐ केशवाय नमः केशवां मां पुनातु। ॐ नारायणाय नमः नारायणां मां पुनातु। ॐ माधवाय नमः माधवां मां पुनातु। अस्तु प्रक्षालाय ऋषिकेशाय नमः गोविन्दाय नमो नमः। पवित्रीधारण्यकृतवाः महापवित्रस्थो वैष्णवो शुकुर्वाः प्रश्वानामुद्भो चित्रेण पावित्रेण शूरस्यारश्मिभिः तस्याते पावित्रापादे पावित्रपूतस्यायतकामः पुण्ये तच्छकेयम्नः। पवित्रीधारण्यकृतवाहं पृथ्वीमन्तर्स्यामि शुक्लं छन्दः कुर्मो देवताः आसंशोधने विनियोगः। ॐ भू ॐ भुवः ॐ स्वाहा ॐ महा ॐ जनः ॐ तपाः ॐ सत्यं भूर्भुवः स्वः। पृथ्वी त्वाहिता लोका देवी त्वं विष्णुहितां तञ्चयमाधार पवित्रं कुरुजासनम् आधारशक्त्यै नमः। कमलासनी नमः पद्मासनी नमः परं सुखायासनी नमः। धरातल देवताभ्यो नमो नमः। हरिः ॐ स्वस्ति न इन्द्रो बृहदः सर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षु अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृथ्वीसवाः मारुतः कृष्णेवातराः शुभं जवानो भीकरेषु जिग्मयाः अग्निजिह्वा मनवः सुदक्षसोनो देव अवसागहन्निहं महा। हरिः ॐ नमः। ॐ हेरबन्धो बलिराजा दानविन्दो महाबलः तेन त्वां प्रतिबन्धनामि रक्षे माञ्चलमाञ्चलः। रक्षासूतं रक्षाकवचं दीर्घायुः कल्याणमस्तु आरोग्यं भवाः सर्वाबाधाविनिर्मुक्तो धनधान्यं सुतावितः मनुष्यो मत्प्रसादेन भविष्यति न संशयाः। रक्षासूतं वदनामि। हरिः ॐ नमः। सर्वदा सर्वकार्येषु नास्तेषां भगवान् मङ्गलाय सतमो हरिः। सर्वाबाधाविनिर्मुक्तो धनधान्यं सुताविताः मनुष्यो मत्प्रसादेन भविष्यति न संशयाः। रक्षासूतं रक्षाकवचं दीर्घायुः कल्याणमस्तु आरोग्यं भवाः। हरिः ॐ नमः। गणेशध्यानत्वाः हस्ते यक्षपुष्पं हृत्वाः मंगलाचार्यपाठं पठते। गणेश ध्यानत्वाः गजाननं भूतगणाधिसेवितं कपेतजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारिकं नमामि विघ्नेश्वरपादपङ्कजं। नमो देवै महादेवै शिवायै सद्गुरुनाः नमः।